क्रीं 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 हूं हूं ह्रीं ह्रीं स्थानात् भ्रष्टैश्च देवैस्तु हिरगिरितटे सङ्गतैः संस्तुताया सङ्ख्याहीनैः समेतम् त्रिदशरिपुगणैः स्यन्दने भाश्वयुक्तैः युद्धे शुम्भं निशुम्भं त्रिभुवनविपदं नाशयन्ती च जघ्ने सास्माकं वैरिवर्गं शमयतु तरसा भद्रदा भद्रकाली ईं ओं काली ह्रीं कंकाली मह्यं सदात्वं कल्याणि मनोहरि यह कवितामव्याहतं सौभाग्यं ते अस्मिन् परमन्त्रहारिणी रं परयन्त्रहारिणी रं अहो परविद्याच्छेदिनि रं ह्रीं स्वाहा स्वाहा। क्रीं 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 हूं हूं ह्रीं ह्रीं शुम्भोर्नेत्रानलेया जननमपि जगत्त्राणहेतोरयासि भूयस्तीक्ष्णातिधारा विदलितदनुजा दारुकं चापि हत्वा तस्यास्रक्पानदुष्टा मुहुरपि कृतवत्यट्टहासं कठोरं सास्माकं वैरिवर्गं शमयतु तरसा भद्रदा भद्रकाली ईं ओं काली ह्रीं कंकाली मह्यं सदात्वं कल्याणि मनोहरि यह कवितामव्याहतं सौभाग्यं ते अस्मिन् परमन्त्रहारिणी रं परयन्त्रहारिणी रं अहो परविद्याच्छेदिनि रं ह्रीं स्वाहा स्वाहा। क्रीं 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 हूं हूं ह्रीं ह्रीं या देवी कालरात्रि तुहिनगिरिसुता लोकमाता धरित्री वाणी निद्रा च माया मनसि च दयिता घोररूपाति सौम्या चामुंडा खड्गहस्ता रिपुहननपरा सोनिता स्वादकामा साहन्याद् विश्ववन्द्या मम रिपुरिवहा भद्रदा भद्रकाली ईं ओं काली ह्रीं कंकाली मह्यं सदात्वं कल्याणि मनोहरि यह कवितामव्याहतं सौभाग्यं ते अस्मिन् परमन्त्रहारिणी रं परयन्त्रहारिणी रं अहो परविद्याच्छेदिनि रं ह्रीं स्वाहा स्वाहा। सद्यश्छिन्नशिरः कृपाणमभयं हस्तैर्वरं बिभ्रति घोरास्यां शिरसासृजासुरचिरामुन्मत्तकेशावळीं सृप्यसृप्रवहां श्मशाननिलयां श्रुत्योश्चवालङ्कृतीं श्यामाङ्गीं कृतमेखलां चमकरैर्देवीं भजे कालिकाम्। तदावत्पर्यन्तं कृतभद्रकाळिको भगवत्प्रवात्मिका सर्वपरविद्याविच्छेदनकारिणी भद्रकाली सुपूजा सुप्रसन्ना वरदा भवतु।